गुरुभ्यो नमः। हरिः ओं। नेत्राजन्यः केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मत्स्योदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, शङ्करशनाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, दौक्षिताय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्तो भूतपिशाचाः ये देवं बालकाः ये ते श्यामविरोधेन ब्रह्मागमसमारवे ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् माको ज्योतिरसमृतं ब्रह्मपूर्वोत्सवं श्रीभगवताग्नेया भगवत्प्रीत्यर्थं शुभे शोभने द्वितीयमुहूर्ते श्रीमहाविष्णोराग्नेया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्दरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन्वर्तमानं व्यावहारिकचान्द्रमानेन श्रीप्लवनामसंवत्सरे शुभपक्षे शुभदितो शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुण विशेषणविशिष्टायाम् अस्यां शुभदितो यजमानस्य गोत्रस्य गौतमशिवोत्रस्य गोपालाचरणं सत्यवचनान्यस्य यामिनीनाम्नस्य धामिनीनाम्नस्य सहकुटुम्बानां गौतमशिवोत्रस्य मृडामाचरणस्य लक्ष्मीनरसिंहानाम्नस्य सहकुटुम्बानां गौतमशिवोत्रस्य कृष्णमाचरणस्य सूर्यमणिनाम्नस्य ऐश्वर्यनाम्नस्य हेमन्तनाम्नस्य सहकुटुम्बानां ब्रह्मशिवोत्रस्य अमरदीपनाम्नस्य कल्याणनाम्नस्य अक्षतलक्ष्मीनतिकानां सहकुटुम्बानां चराचरगोत्रस्य अशोकचरणनाम्नस्य लक्ष्मीबायं सन्तोषकुमारनाम्नस्य नवज्योतिनाम्नस्य कार्तिकेयनाम्नस्य भानुप्रियानाम्नस्य स्वातिनाम्नस्य सहकुटुम्बानाम् उपनिरगोत्रस्य अशोकयादवनाम्नस्य रूपाणीनाम्नस्य कौशिकनाम्नस्य तोरल्यादवनाम्नस्य सहकुटुम्बानां सुवर्णसुभद्रस्य चन्द्रमूर्तिनाम्नस्य वैशालीनां सहकुटुम्बानां पालकुलगोत्रस्य वेङ्कटरमणारीणां श्रीदेवीनां सायमनक्षणां सायमनोदराणां सहकुटुम्बानां शरशालगोत्रस्य नारायणनाम्नस्य अन्नपूर्णशशाङ्कानां कृष्णाचार्यां सहकुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डिनाम्नस्य उमानाम्नस्य सायीकृतं सहकुटुम्बानां मिथुनगोत्रस्य शरच्चन्द्रारेड्डाम्नस्य सुप्रियानाम्नस्य विवेकानन्दस्य भगवान्रेड्डं चौहानं सहकुटुम्बानां मिथुनगोत्रस्य हर्षवर्धनरेड्डाम्नस्य मनीषानाम्नस्य नरसिंहरेड्डं विनोदिनं सहकुटुम्बानां साङ्ख्यानगोत्रस्य श्रीचरणनाम्नस्य विजयलक्ष्मणं श्रीकान्तानाम्नस्य अनुशनं वाद्यकानं श्रीनाथनं स्रवन्तिनं सहस्रं सहकुटुम्बानां कश्यपगोत्रस्य मुकेश जयसिंहनाम्नस्य सोनीनाम्नस्य विकासनं अभिषेकनं सहकुटुम्बानां चिरकुलगोत्रस्य महिपालनाम्नस्य मध्यानाम्नस्य ऐश्वर्यं कवितानां सहकुटुम्बानां सौरसेनगोत्रस्य मनोचार्यनाम्नस्य सुजातानाम्नस्य कृष्णानाम्नस्य बाल्यवेङ्कटं सहकुटुम्बानां दामेन्द्रगोत्रस्य वेङ्कटरमणानाम्नस्य लक्ष्मीनां सहकुटुम्बानाम् अपवनशिवगोत्रस्य वंशीक्षणं हेमधनं सहकुटुम्बानां वैद्यमहाशिवगोत्रस्य विजयकुमारनाम्नस्य कल्याणनाम्नस्य विष्णुवर्णिकानाम्नस्य युवांशर्याणां सहकुटुम्बानां विपुलशेखरगोत्रस्य विकासनाम्नस्य पावनीनाम्नस्य लक्ष्मी श्रीनाम्नस्य वैभवनं सहकुटुम्बानां अच्युतगोत्रस्य भानुशङ्करनाम्नस्य अनितानाम्नस्य रवि आनन्दनाम्नस्य निशनाम्नं सहकुटुम्बानां विपुलपालगोत्रस्य मल्लेशनाम्नस्य नागमणिनाम्नस्य परमेश्वरं साहित्यानां माधवनं सहकुटुम्बानां विपलगोत्रस्य नागवेङ्कटसन्दीपनाम्नस्य मोनिकानाम्नस्य ज्ञानतीर्थनाम्नस्य वेङ्कटरामनाम्नस्य श्यामलानां सहकुटुम्बानां क्षणकलगोत्रस्य नरेशनाम्नस्य नागराजनाम्नस्य मनीश्वरनाम्नस्य सात्विकनाम्नस्य मन्वेटांस्य मनन्मनं सहकुटुम्बानां पैलुपालगोत्रस्य बाबुरानाम्नस्य शिवकुमारीनाम्नस्य कृष्णकिरणनाम्नस्य विनयकार्तिकनाम्नस्य दीप्तिमाननाम्नस्य प्रियानाम्नस्य रोहितानां सहकुटुम्बानां पद्मनाभगोत्रस्य सत्यनारायणस्य चन्द्रकलानाम्नस्य नवीनकुमारनां सुनीतानाम्नस्य सहस्रांस्य लक्ष्मीनां सहकुटुम्बानां ज्ञानकुलगोत्रस्य मोहनरेड्डिनाम्नस्य वाणीनाम्नस्य ऋषिकेशरेड्डं सहकुटुम्बानां चरितनागोत्रस्य वेणुगोपालनाम्नस्य उमादेवीनाम्नस्य हर्षवर्धनेन मरिवर्धनेड्डं सहकुटुम्बानां बसवनेलगोत्रस्य शिवप्रसादनाम्नस्य स्वातिनाम्नस्य सौरतेजनाम्नस्य सुब्बारावनाम्नस्य वेङ्कटरमणां सहकुटुम्बानां भारद्वाजगोत्रस्य अनितानाम्नस्य शेषुनाम्नस्य वेङ्कटश्रीकान्तं सहकुटुम्बानां कौंडिन्यगोत्रस्य नरेन्द्रगौडनाम्नस्य अनितानां शशिधरगौड श्रीगौड सुचरितानाम्नस्य साहित्यगौड
आदित्यगौंडन्यस्य कृतिकानन्दस्य विनयकुमारगौंडन्यस्य बुद्धिगौंडन्यस्य सहगुरुभ्यो कौंडिन्यगोत्रस्य श्रीधरगौंडन्यस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसाईगौंडन्यस्य द्राव्यानन्दस्य सहगुरुभ्यो कौंडिन्यगोत्रस्य नागभूषणगौंडन्यस्य स्वरूपिणीनन्दस्य साईतेजगौंडन्यस्य संगीतानं सहगुरुभ्यो जगताभरणगोत्रस्य वेङ्कटरमणमूर्तिनन्दस्य शरणनन्दस्य फल्गुनिनन्दस्य सहकुटुम्बानां रामानुजगोत्रस्य संदीपनन्दस्य श्रावणं श्रेयांसनं सहकुटुम्बानां भास्वतब्रह्मशिवोत्रस्य नागराजुनन्दस्य श्रीलतानन्दस्य शिवकुमारनन्दस्य आकाङ्क्षनं सहकुटुम्बानां नागस्य गोत्रस्य शान्तस्वरूपात्रणन्दस्य प्रवाणमयानं सहकुटुम्बानां मिथुनकुलगोत्रस्य ईश्वररामनन्दस्य सत्यवतीनन्दस्य लोकेशनन्दस्य अमितानन्दस्य गुलशरणनन्दस्य मिहिरानन्दस्य ईश्वरनन्दस्य श्रीलतानन्दस्य निखिलानन्दस्य निकितानन्दस्य गान्धीनन्दस्य नीतूनन्दस्य निधीश्रीणं सहकुटुम्बानां आत्रेयगोत्रस्य चौरीनारायणमूर्तिनन्दस्य करुणाश्रीणं सहकुटुम्बानां कौंडिन्यगोत्रस्य कनकराजुनन्दस्य दीपनन्दस्य रक्षितनं सहकुटुम्बानां मुक्मिनीलगोत्रस्य शिवशंकर रेड्डिनन्दस्य दोषणं सहिष्णुनं विनोदं सहकुटुम्बानां तिलकरगोत्रस्य पवनकुमारनन्दस्य पद्मावती रमणनन्दस्य राजवीनं सहकुटुम्बानां वसिष्ठमहर्षिगोत्रस्य किरणकुमारनन्दस्य प्रियङ्कानन्दस्य ईक्षितानन्दस्य जयरामनं सहकुटुम्बानां दक्षिणमहाविद्यगोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य भानुतेजनन्दस्य महिरानन्दस्य गौतमनं सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतानन्दस्य सुवर्णनं संहितानं चरितानं सहकुटुम्बानां भारद्वाजगोत्रस्य सांबशिवदीपनन्दस्य शैलजानन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य प्रभादेवीनं सहकुटुम्बानां वसिष्ठमहर्षिगोत्रस्य साईदिनेशनन्दस्य श्रावणं श्रीहन्नं सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहनरावनन्दस्य रेणुकानन्दस्य साईप्रेक्षानन्दस्य प्रीतिनन्दस्य सहकुटुम्बानां चन्द्रकुलगोत्रस्य सन्तोषकुमारनन्दस्य रजितानन्दस्य वेङ्कटम्मानं सहकुटुम्बानां गौतमगोत्रस्य पट्टाभिरामचरणनन्दस्य माधवेनं सहकुटुम्बानां भार्गवगोत्रस्य रविचन्द्रनन्दस्य रामानिलानं सहकुटुम्बानां मातृगोत्रस्य एयं वंशनन्दस्य लक्ष्मीदिव्यानन्दस्य लक्ष्मीप्रख्यानं सहकुटुम्बानां निलूरगोत्रस्य रवीन्द्रनाथरेड्डन्यस्य सुभाषणं निहारिकारेड्डन्यस्य कार्तिकरेड्डन्यस्य रामसुब्बारेड्डन्यस्य नागलक्ष्मणं सहकुटुम्बानां अष्टपरशिवोत्रस्य अनन्तं सविशनं सहकुटुम्बानां कश्यपरशिवोत्रस्य प्रवीणकुमारनन्दस्य उमानन्दस्य रत्नन्दस्य मानसनं सहकुटुम्बानां मणिगोत्रस्य सर्वज्ञबाईनन्दस्य भाग्यानन्दस्य श्रीनिवासनं कवितानं सिद्धार्थनं सहस्रणं सहकुटुम्बानां सम्पद्गोत्रस्य इंदिराबाईनन्दस्य मोहन शिवकुमारनं ज्योतिनं अभिषेकं सहकुटुम्बानां मुनिगोत्रस्य राजेन्द्रनन्दस्य निर्मलनं नितीशं गणेशं सहकुटुम्बानां पुरसारगोत्रस्य अभिषेकं रेणुकानन्द जयचन्द्रं नियांशं सहकुटुम्बानां भारद्वाजगोत्रस्य सप्तशानन्दस्य अवानन्द विनायकं सहकुटुम्बानां मार्कण्डेयगोत्रस्य श्रीकान्तरामस्य महेश्वरनन्दस्य अक्षित्रं महाराष्ट्रं सहकुटुम्बानां सौरलगोत्रस्य विश्वनाथ प्रताप्यादवनन्दस्य सदनानन्दस्य श्रेयांशयादवनन्दस्य नितीक्षयादवनं सहकुटुम्बानां पशुपतिगोत्रस्य अशोककुमारः शारदानन्दस्य हरीशनन्दस्य विक्टोरियानन्दस्य दियानन्द सिद्धानन्द सहकुटुम्बानां पाण्डवगोत्रस्य बालकृष्णानन्दस्य मञ्जुलानन्दस्य नीरजानन्दस्य हेसनन्दस्य मेयसनं देवार्थं सहकुटुम्बानां वडकरगोत्रस्य सत्यवतीदेवनन्दस्य फणिकुमारनन्दस्य श्रीगौरनन्दस्य कृष्णानन्दस्य अर्जुननन्दस्य पारसरनन्दस्य श्रीनन्दं सहकुटुम्बानां सौगर्लगोत्रस्य दयानन्दयादनन्दस्य वरलक्ष्मीनन्दस्य वाणीशनन्दनन्दस्य नागराज्यादनं सहकुटुम्बानां कुलमालगोत्रस्य रोचननन्दस्य हिन्दूनन्दस्य अखितनन्दस्य निष्ठानं सहकुटुम्बानां कन्नूरगोत्रस्य साईकिरणनन्दस्य प्रतिमानं षण्मुखनन्दनं सहकुटुम्बानां कुशलगोत्रस्य कोसलगोत्रस्य नरसिंहनन्दस्य विजयलक्ष्मी चन्द्रशेखरनन्दस्य लतानन्द सहकुटुम्बानां कोसलगोत्रस्य पीतर्षणस्य राजनं चन्द्रहासिनन्दस्य पुनर्नवीनं सहकुटुम्बानां भारद्वाजगोत्रस्य रसंबालनन्दस्य
संजयनंदस्य ऐश्वर्यनंदस्य शिखानंद कार्तिकेयनंद सहब्रह्माणं यमनोत्मस्य शंकरानंदस्य शोभाराणीनंदस्य शिवकुमारनंदस्य राधिकानंदस्य गायत्रीनंदस्य महेशनंद प्रियानंद सहब्रह्माणं कौंडिन्यवर्तस्य जयरामगौडनंदस्य रानीनंदस्य रविकुमारन निकितानंदस्य हर्षवर्धन सहब्रह्माणं चंद्रपालवर्तस्य हरिप्रसादजन ज्योतिन जितेन्द्रप्रसाद विनीतप्रसाद सहब्रह्माणं परशुरामवर्तस्य जयकुमार प्रसादेव सारिद्रं सर्वेण सहब्रह्माणं कौंडिन्यवर्तस्य वासुगौनंदस्य काव्यानंदस्य प्रणवीनंद जयस्विनंद ब्रह्मांड महाराष्ट्रवर्तस्य हनुमन्तरावनंदस्य लक्ष्मीनंदस्य पार्थानंदस्य स्वातिनंदस्य रत्नमहेशनंद ब्रह्मांड सनातनवर्तस्य रघुचारिनंदस्य लावण्यनंदस्य दीपकनंदस्य पवन सिंधुचारिणंद ब्रह्मांड सनातनवर्तस्य लोकात्रिणंतरणस्य विनंद जयमानंद ब्रह्मांड पुनर्नवर्तस्य कोटेश्वरानंद शिशुकुमारनंदस्य वेंकटसायन सच्चिदानंद ब्रह्मांड गार्गीवर्तस्य संजयनंद रविनंदस्य भास्करनंद ब्रह्मांड पालकैवतस्य सोमयनंदस्य रूपादेवीनंदस्य शरण्यनंदस्य नितीशनंद ब्रह्मांड शिववर्तस्य साईकिरणनंदस्य हेमलतनंद शेषरस्य पद्मनंद ब्रह्मांड मुनिपालवर्तस्य सुधाकरिणं सर्वजनंदस्य अंजीकृष्णनंदस्य हरिविज्ञान करावेद मयूरनंद ब्रह्मांड नगुटवर्तस्य वरुणकुमारेण दुष्पंडकेन वदन्मोहनचंद्र पुलचंदेवनंद ब्रह्मांड कौंडिन्यवर्तस्य दशरथनंदस्य राजेश्वरीनंदस्य हर्षवर्धन गौडनंदस्य सहब्रह्माणं सनातनवर्तस्य सिद्धार्थनंदस्य प्रियदर्शनस्य शोभानंद सहब्रह्माणं मोदनवर्तस्य रामभूपालनंदस्य श्रावणनंदस्य गोवर्धनरेड्डी विजयलक्ष्मण सहब्रह्माणं मार्कण्डेयवर्तस्य वेणुगोपालनंदस्य वाणीश्वरनंद विनीतन दशरथनंद सहब्रह्माणं कौनवर्तस्य अच्युतरेड्डनंदस्य पद्मनंदस्य राजेश्वरीनंद नम्रतानंद सहब्रह्माणं वेदबालवर्तस्य रविशंकरनंदस्य धीरनंदस्य उमामहेश्वरन विजयलक्ष्मण सहब्रह्माणं वशिष्ठवर्तस्य विश्वनाथरवीन्द्रनंदस्य निर्मलानंदस्य विजयत्वं सहब्रह्माणं आरद्वजवर्तस्य मदनरनंदस्य निखिलानंद सहब्रह्माणं गायत्रीवर्तस्य रमादेवीनंद मनोदनं सूर्यरावणं सहब्रह्माणं कौंडिन्यवर्तस्य श्रीहरिहर भास्कर पल्लम राजू शर्मानंदस्य मीनाक्षी देवीनंदस्य तेजस्विनंद महेश्वरनंद हरिहर भास्कर पल्लमल शर्मानंदस्य मीनाक्षी देवन तेजस्विनंद सहब्रह्माणं टंगुटलवर्तस्य संतोष रेड्डीनंदस्य उषा श्रीनंदस्य अंजनी रेड्डीनंदस्य प्रत्येक रेड्डीनंदस्य सहब्रह्माणं कौंडिन्यवर्तस्य वासंतगौडनंदस्य साई ज्योतिनंदस्य दीपाचौडनंदस्य नक्षत्रं दावित्रणं सहब्रह्माणं मुनुगौडवर्तस्य वीरप्रवीणं चैतन्यानंदस्य अष्ट निर्वाणं सहब्रह्माणं शिववर्तस्य रंजनकुमार शरणानंद सूर्यकुमारनंदस्य कार्तिकेयनंद सहब्रह्माणं नागेंद्र महर्षवर्तस्य रंजितकुमारनंदस्य मनीषानंदस्य रेणुकानंदस्य धीरनंदस्य ध्रुवनंदस्य गौतमकुमारनंद सहब्रह्माणं गौतमशिववर्तस्य फणिकुमारनंदस्य सौजन्यनंदस्य वेंकटनागरदर्शन सहब्रह्माणं सूर्यकलावर्तस्य राजेंद्रनंदस्य सूर्यकरानंदस्य शिवरामकृष्णप्रसन्न बालाजी प्रसादनं कलावतीनं सहब्रह्माणं नंदीवर्तस्य वीरवेंकटसत्यनारायणवर्मनंदस्य वाणीनंदस्य सुगंधर्वानंदस्य लक्ष्मीश्वरनं दयानं दर्शिनं सहब्रह्माणं वसिष्ठवर्तस्य वेंकटसौम्राजनंदस्य शिल्पनंदस्य दियारसर्जनं सहब्रह्माणं देवत्रवर्तस्य जगन्मोहनदानंदस्य गावनं सायमानसनंदस्य भारतनं सहब्रह्माणं राजनाटवर्तस्य श्रीकल्याणनंदस्य सुधारनं श्रीवैष्णवनं सहब्रह्माणं रेणुवर्तस्य अश्वजनंदस्य पावननंदस्य टीजनंदस्य रियांशनं सहब्रह्माणं वेदवर्तस्य राकेशनं सहब्रह्माणं कोणावर्तस्य दुर्गाप्रसादनंदस्य तब्रश्वरनंदस्य यशवंतवेंकटसाईकुमारनंदस्य श्यामिका गौरप्रियानं सहब्रह्माणं सुवर्णसवर्तस्य ऐक्यमित्रानंदस्य श्रुतिनंदस्य आरक्षनंदस्य ज्ञानेश्वरनंदस्य रत्नमालनंदस्य सहब्रह्माणं परिवर्तस्य अरुणकुमारनंदस्य अभिदानंदस्य पुनार्जनंदस्य प्रवर्तनंदस्य सहब्रह्माणं परिवर्तस्य अनिलकुमारनंदस्य सत्यशतनंदस्य सुदीक्षानंदस्य समन्तिकानंदस्य चंद्रकलानंदस्य सहब्रह्माणं तिरुगुडवर्तस्य मोहनरेड्डनंदस्य सुजितानंदस्य श्रीरामकृष्णनंदस्य श्रीलक्ष्मणानंदस्य राजारेड्डनंदस्य सहब्रह्माणं कमलवर्तस्य रजयगौडनंदस्य मंगमानंदस्य साईरंगौडनंदस्य सहब्रह्माणं निजंडवर्तस्य वेंकटगुरुचरण कार्तिकनंदस्य
मधुरमानस्य महालक्ष्मी सायुज्योतिनाम्यस्य श्रीनिवासरावनाम्यस्य सत्यवादिनां जयब्रह्मानं काप्रवेणगोत्रस्य राधेनाम्यस्य अंजम्मानाम्यस्य कृष्णानाम्यस्य खड्गामणिनाम्यस्य श्रीकान्तनाम्यस्य मरुणिनां ज्योत्स्नानं जयब्रह्मानं भजिकामगोत्रस्य राधेकृष्णानाम्यस्य ममतानाम्यस्य दीपकनाम्यस्य वैशालीनाम्यस्य वेङ्कटरावनाम्यस्य लीलानाम्यस्य जयब्रह्मानं पद्मरेड्डिगोत्रस्य श्रीकान्तनाम्यस्य ममतानाम्यस्य श्रेयानाम्यस्य मुकुन्दरामरदानं जयब्रह्मानं कौण्डिन्यगोत्रस्य श्रीनिवासराजनाम्यस्य कृष्णकुमारीनाम्यस्य ऋषिकेशनाम्यस्य श्रीलक्ष्मीनाम्यस्य नवीननाम्यस्य अभिनन्दनं जयब्रह्मानं जयचन्द्रगोत्रस्य चन्द्रशेखररेड्डिनाम्यस्य माधुरीनाम्यस्य साईकृष्णारेड्डिनाम्यस्य वज्रम्मानं जयब्रह्मानं पार्वतीगोत्रस्य प्रलयनाम्यस्य हेमवर्धन सिद्धार्थनाम्यस्य भार्गवनाम्यस्य चारुहासनाम्यस्य सुरतिदेवं जयब्रह्मानं कौण्डिन्यगोत्रस्य श्रीधरगौडनाम्यस्य एकनाम्यस्य हर्षवर्धनाम्यस्य परिणयनं जयचन्द्रगोत्रस्य प्रभाकरेड्डिनाम्यस्य रामानुजनाम्यस्य नागेश्वरेण जयब्रह्मानं कौण्डिन्यमुनिगोत्रस्य नरसिंहानं सुमित्रं लक्ष्मीपतिनाम्यस्य गीतानाम्यस्य वेदानाम्यस्य आराध्यानं जयब्रह्मानं मुनिगोत्रस्य दद्ला वेङ्कटेश्वरनाम्यस्य वेङ्कटरत्ननाम्यस्य रमेशं जयब्रह्मानं जयन्द्रगोत्रस्य श्रीनिवासनाम्यस्य पूर्णिमानाम्यस्य राहुलनाम्यस्य रमेशेन जयब्रह्मानं बलिदत्तगोत्रस्य वेङ्कटेश्वरनाम्यस्य लक्ष्मीनाम्यस्य वेङ्कटसाहित्यनाम्यस्य जयब्रह्मानं मराफलगोत्रस्य विजयकुमारनाम्यस्य नागराज सुन्दरकुमारनाम्यस्य अनुषानाम्यस्य सामिना श्रेयानं साईकरं राजेश्वरनं जयब्रह्मानं कुण्डकुलगोत्रस्य नागराजनाम्यस्य कृष्णवेणनाम्यस्य विनीतनाम्यस्य कीर्तनं रघुरामानं जयब्रह्मानं गिरिराजगोत्रस्य श्रीनिवासरावनाम्यस्य धनलक्ष्मणस्य आयतनं पारसरदनं जयब्रह्मानं कौण्डिन्यगोत्रस्य सुनीलनाम्यस्य श्रीकरणं धीरजनं शरणं जयब्रह्मानं जगदीश्वरस्य विजयगोपालनाम्यस्य लक्ष्मीकुमारनाम्यस्य शरत्चन्द्रनाम्यस्य लासनसिद्धाञ्जितेन्द्रनं जयब्रह्मानं सुतेशनगोत्रस्य नागभूषणं रजितानाम्यस्य वीरेन्द्रनाम्यस्य समाजश्रीनाम्यस्य आश्रित्य मनीषा माध्यनं यान्तं जयब्रह्मानं देवगोत्रस्य कुमारबाबुनाम्यस्य प्रशान्तिनं यजुर्वेदकुमारनाम्यस्य वेङ्कटरमणनाम्यस्य आनन्दमनं जयब्रह्मानं संगमगोत्रस्य मधुसूदननाम्यस्य पद्मावतीनाम्यस्य हरिप्रसादनाम्यस्य मञ्जुलानाम्यस्य गगनानाम्यस्य चन्द्रप्रकाशनाम्यस्य दोचनप्रियां देवीशनं जयब्रह्मानं बैडपालगोत्रस्य अमरेन्द्ररेड्डिनाम्यस्य लिङ्गरेड्डिनाम्यस्य वसुमतीनाम्यस्य विजयभास्कररेड्डिनाम्यस्य हरिप्रियानाम्यस्य तन्वीरेड्डिनाम्यस्य मन्वीरेड्डिनं जयब्रह्मानं नीलकण्ठगोत्रस्य किरणकुमारनाम्यस्य माधवेन जन्मायत लिङ्गनं समुद्रणं जयब्रह्मानं भक्तगोत्रस्य लिङ्गनाम्यस्य लावण्यनाम्यस्य अञ्जनानाम्यस्य मणिहासनं जयब्रह्मानं चण्डेश्वरगोत्रस्य विवेकानन्दनाम्यस्य लीलावतीनाम्यस्य विक्रान्तनाम्यस्य पद्मिनाम्यस्य मनस्विनाम्यस्य हर्षन्नं जयब्रह्मानं वेणुगोत्रस्य माधवेन जयब्रह्मानं तलाडिगोत्रस्य शेखरं तलाडितं दीक्षानं जयब्रह्मानं गब्रमादिगोत्रस्य राजेश्वरनाम्यस्य पुष्पनाम्यस्य अभिषेकश्रुतिप्रियानं जयब्रह्मानं मात्रेयगोत्रस्य वेङ्कटगोपालकृष्णमूर्तिमानं वेङ्कटगोपालकृष्णमूर्तिनाम्यस्य सत्यपालनागसुन्दरनाम्यस्य वेङ्कटसूर्य अच्युतानन्दसुब्रह्मण्यस्य लीलाहरिप्रियनं जयब्रह्मानं मार्कण्डेयगोत्रस्य श्रीनिवासनाम्यस्य मालतीनाम्यस्य लक्ष्मीकान्तं जयब्रह्मानं पशुपतिनाम्यस्य साईनाथनाम्यस्य माधवेन जयब्रह्मानं कलान्तिगोत्रस्य धर्मेन्द्रनाम्यस्य शोभानाम्यस्य अक्षत्रं राजगणं जयब्रह्मानं वैदिकगोत्रस्य वरदकृष्णमूर्तिनाम्यस्य वेङ्कटनाथनाम्यस्य आनन्दमनं दुर्गालक्ष्मीचं मणिकण्ठनाथस्य नागलक्ष्मणं जयब्रह्मानं मार्कण्डेयगोत्रस्य नितेशनं ऋतिकं जयब्रह्मानं भार्गवगोत्रस्य विजयकृष्णं विद्यानाम्यस्य जयब्रह्मानं कारकगोत्रस्य वट्टाभिरामनाम्यस्य भारतसरस्वतीनाम्यस्य रविकुमारनाम्यस्य लक्ष्मणमादित्यनाम्नं जयब्रह्मानं बेसलगोत्रस्य नरसयनाम्यस्य ललितानाम्यस्य वरुणकुमारनाम्यस्य तरुणनाम्यस्य वन्दनानाम्यस्य जयब्रह्मानं अक्षन्द्रगोत्रस्य सुब्रह्मण्यनाम्यस्य पल्लवीनाम्यस्य नव्येशनं साईचरणं जयब्रह्म वीणाकरगोत्रस्य श्रीनिवासनाथ दिव्यानंद वरुणदेवनं जयब्रह्म चण्डेश्वरगोत्रस्य अशोकनाम्यस्य प्रेमलतानाम्यस्य राहुलनाम्यस्य राकेशनाम्यस्य श्यामरावनाम्यस्य निर्मलाकुमारीनाम्यस्य दिवाकरं च निधनं जयब्रह्मानं अश्वेश्वरगोत्रस्य रमेशकुमारनाम्यस्य सुवर्णं च कार्तिकनं जयब्रह्मानं चमेन्द्रगोत्रस्य कृष्णनाम्यस्य निर्मलानं च शिवाननं जयब्रह्मानं मात्रेयगोत्रस्य आदित्यनिहारिकनं जयब्रह्म जयवलगोत्रस्य श्रीधरेड्डिनाम्यस्य प्रसन्नलक्ष्मणाम्यस्य सन्तोषरेड्डिदेशरेड्डिनं जयब्रह्मानं चोडलगोत्रस्य महेन्द्रयादनाम्यस्य कुमारनाम्यस्य स्नेहानाम्यस्य साईशरणनाम्यस्य मनोजनाम्यस्य मल्लिकार्जुनाम्यस्य पद्मनाम्यस्य जयब्रह्मानं
बसवेश्वरगोत्रस्य रमेशकुमारनाम्नस्य सुवर्णनाम्नस्य कार्तिकनाम्नस्य सह कुटुम्बानां चन्द्रगोत्रस्य कृष्णनाम्नस्य निर्मलानाम्नस्य शिवानीनाम्नस्य सह कुटुम्बानां मात्रेगोत्रस्य आदित्यनाम्नस्य निहारिकानाम्नस्य सह कुटुम्बानां चेकोलगोत्रस्य श्रीधर रेड्डिनाम्नस्य भसेनाक्षरस्य सन्तोषस्य देशस्य जागरमठ सोलगोत्रस्य महेन्द्रयादनाम्नस्य उमाराणीनाम्नस्य स्नेहानाम्नस्य साई शरणनाम्नस्य मनोष्णाम्नस्य मल्लिकार्जुनस्य पद्मानां सहकुटुम्बानां कौलिकगोत्रस्य अलोककुमार संगीतकुमारनाम्नस्य हेमानां द्रियार्चनं सहकुटुम्बानां देवतगोत्रस्य सूर्यकुमारनाम्नस्य उषानाम्नस्य महाजनं सन्दीपनां सहकुटुम्बानां सनातनगोत्रस्य बालयन जनार्दनाम्नस्य आनन्दाम्नस्य सौजन्यनाम्नस्य धनुष्लक्ष्मण रामकृष्णलक्ष्मण सहकुटुम्ब वेदरसगोत्रस्य रामकृष्ण सीतालक्ष्मण श्रीलक्ष्मण अन्नपूर्णं सहकुटुम्बानां आर्यबालगोत्रस्य वेङ्कटस्वामिनाम्नस्य पद्मावतीनां नित्यस्य मायित्रं सुन्यमन् वेङ्कपानं सहकुटुम्बानां अनन्तस्वरस्य रत्नं राजेशनं सहकुटुम्बानां अक्षन्द्रगोत्रस्य नरसिंहरावनाम्नस्य स्वप्नानाम्नस्य लक्ष्मीकान्तनाम्नस्य हेमन्तनाम्नस्य लक्ष्मीसा साई शरदनं सहकुटुम्बधनाथ वेङ्कटेश्वरगोत्रस्य वेङ्कटेण्डं श्रीदेवीनं मन्वितनं सहकुटुम्बं देशगोत्रस्य राघवेश्वररावनं रमादेवीनाम्नस्य रविकिशन् देवदेवं नवीनागशेषनं सहकुटुम्बं नुणिशगोत्रस्य वेणुमाधवनाम्नस्य मोहनशरण इत्यसहितं जयत्रसहितं सहकुटुम्बं आनन्दगोत्रस्य श्रीनिवासं मञ्जन साईकृष्ण अग्रहणं सहकुटुम्बानां काशीपरिषगोत्रस्य निखिलनां सर्वेषां सहकुटुम्बानां पालकुलगोत्रस्य महेन्द्रेण्डं गीतां ऋषिकरेण्डं सहकुटुम्बं चण्डोजगोत्रस्य अभिनां राधिकानां अविनाशांस्य वीरशां लक्ष्मीनां सहकुटुम्बानां मुनगडगोत्रस्य वेङ्कटनारायणनाम्नस्य श्रीजातनं यदिरा श्रीनिवासनं मोहनं सहकुटुम्बं बैरिपालगोत्रस्य कोटवीरवेङ्कटसत्यनारायणाम्नस्य श्रीलक्ष्मीनाम्नस्य साईदुर्गानाम्नस्य वेङ्कटतेजनाम्नस्य सहकुटुम्बं नागेश्वरगोत्रस्य श्रीनिवासाम्नस्य स्वातिराणीनाम्नस्य यशुकानाम्नस्य शशिकानं सहकुटुम्बं सत्यक्रमऋषिगोत्रस्य भानुप्रकाशनाम्नस्य नागरेखानाम्नस्य योगाश्मनाम्नस्य पाण्डुनाम्नस्य भाग्यमानं सहकुटुम्बानां अक्षन्तरगोत्रस्य भिक्षवादनं सत्यमनं श्यामकुमारं साईकुमारं स्वातनं सहकुटुम्बानां गार्गेगोत्रस्य श्रीनिवासं वसन्तं निहेदं नितेन्द्रं सहकुटुम्बं गणाभरणं गोत्रस्य साईलुनाम्नस्य लक्ष्मण हेमन्तजसन्नाम्नस्य नन्दीनाम्नस्य आय गिरिधरं संगीतं सहकुटुम्बं कौण्डिन्यगोत्रस्य पारिजातनाम्नस्य वेङ्कटेशनाम्नस्य मञ्जुलक्ष्मणचरणं सहकुटुम्बं लक्ष्मणगोत्रस्य सप्तमं नागेन्द्रं नितिनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य वेङ्कटकृष्णफणीन्द्रनाम्नस्य अंजनी विजयकुसुमकुमारनाम्नस्य विष्णुतेज कार्तिकं सहकुटुम्बानां कौण्डिन्यगोत्रस्य प्रदीपनाम्नस्य पद्मावतीनाम्नस्य वासन्तनाम्नस्य बालमहेशं सहकुटुम्बानां श्री भगवताय प्रिया भगवत्प्रीत्यर्थं संज्ञां श्री देवी पोषण देवता पूजा दृश्यं ध्यानं सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायण नमस्ते श्रीमाते नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नविग्रहार्थं मख्यताय समर्पयामि पादयोः आद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि समर्पयामि हस्तेग्मार्तं पुष्पं सर्पं यज्ञोपवेदं यज्ञोपवेदं परमं पवित्रं गदापदेभ्यः सहदं भ्रष्टादु आयुष्यमप्रियं प्रजमं च शुभ्रं यज्ञोपवेदं बलमस्तुतेजः यज्ञोपवेदार्थं पुष्पाख्यतां समर्पयामि श्रीमात्रे नमः अलङ्करणार्थं पुष्पं समर्पयामि हिमासुमतश्रेष्ठदिव्यपुष्पा दिवाचिता पूता ब्रह्म पवित्रेण भूता सूर्यस्य रश्मिभिः अलङ्करणार्थं पुष्पान् समर्पयामि श्रीमात्रे नमः नानाविधपरिमलपत्रपुष्पं पूजां करिष्ये ॐ प्रकृत्यै नमः विद्याय नमः श्रद्धाय नमः विभूत्यै नमः सुरभ्ये नमः परमात्मिकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः सचये नमः स्वाहाय नमः स्वधाय नमः सुधाय नमः धन्याय नमः हिरण्य लक्ष्मण नित्यकृष्णगवावर्त्यै नमः आदित्ये नमः दित्ये नमः दीप्त्याय नमः वसुदाय नमः वज्राय कमलाय नमः कान्ताय नमः कामाक्षे नमः क्रोधसम्भवाय नमः अनुग्रहप्रदाय नमः उद्धये नमः अनघाय नमः अशोकाय नमः हरिवल्लभाय नमः अमृताय नमः दीप्ताय नमः लोकशोकविनाशिने नमः धर्मनिलयाय नमः करुणाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्महस्ताय नमः पद्माक्षे नमः
पद्मसंभवे नमः पद्माप्रियाय नमः रमाय नमः रत्नमालाधराय नमः देव्यै नमः पद्मिन्यै नमः पद्मगन्धिन्यै नमः पुण्यगन्धाय नमः सुप्रसन्नाय नमः प्रसन्नाक्षय नमः नारायण समाश्रिताय नमः दारिद्र्यभञ्जन्ये नमः सर्वभद्रवाण्ये नमः नवदुर्गाय नमः महाकाल्ये नमः ब्रह्मविष्णुदेवाय नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्ये नमः केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः बृहदोत्तमाय नमः अधोक्षिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः ओं जातवेदस्य सनमामसोमराति यदोनिदहाति वेदः सनः परुषति दुर्गानि विश्वानादेव सन्दन्दवेदात्यग्ने तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टाः दुर्गां देवीं शरणमहं प्रपद्ये अतः सिद्धरसे नमः अग्ने त्वं पारयामव्योऽस्मान् स्वस्ति बृहद्दुर्गानि विश्वाः ओष्ठपृथिवी बहुलान पूर्वे भवा तुरकाय तनयाय संयोः विश्वानो दुर्गः जातवेदस्य नाम वेदादिपरिषे अग्ने अत्यमं मनसा गुणानो अस्माकं भूत्ववितः तनूनां प्रतनाजितगुं सहमानमुग्रमग्निगुं हवेम परमानदस्तात् तानाः परुषति दुर्गानि विश्वाः क्षामद्देवो अदितविदात्यग्निः प्रश्नोषितमेभ्योर्नरेषु तनाच्च होत नव्यच्छतत्सि स्वाञ्चाग्ने तनुमं विप्रिय स्वास्मभ्यञ्जसोपगमय विश्वा गोभिर्दृष्टमय्योनिषत्यन्तवे इन्द्रविष्णु अनुसञ्चरेमनागस्य पृष्ठमहिलं वदानो वैष्णवीं लोक इहमादयन्तां कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात् ॐ शान्तिः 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 नानाविधपरिमलपत्रपुष्पपूजां समर्पयामि धूपम् नानाविधपरिमलपत्रपुष्पपूजां समर्पयामि धूपम् सत्यं वर्तेन परिशिन्दमस्तमृतो वस्त्रनमसि युजस्करभागं समर्पयामि ताम्बूलार्थम् अष्टाङ्गोपयं कर्पूरनीराजनम् ओम वीरानन्तरं शुद्धात्मनीयं समर्पयामि सर्वस्वं राजाधिराजाय प्रथय दाग्ने नमो वयं वै श्रवणाय कुर्महे तवयं कामकामानि मह्यं कामेश्वरो वै सर्वमङ्गलधुर्गवैराय वै श्रवणाय महाराजाय नमः ब्रह्म
ओं तद्वायु ओं तदात्मा ओं तत्सत्यम ओं तत्सर्वम ओं तत्पुरोक्रमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं मेघ्नास्त्वं शर्कारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं रजमदानः भोज्यतिरसमृतं ब्रह्म भोर्भो सर्वं विधानसर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्माणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवं वेदोक्तवर्णदित्या मंत्रपुष्पन्नर्प्य प्रदक्षिण नमस्कार साष्टांग नमस्कार अग्र नमस्कार पूजन नृत्य मंत्रहीनं याहीनं भक्तिहीनं परमेश्वरी पूजन या देवी परिपूर्णस्मिन् द्यावाहनं षोडशोपचार पूजां समर्पयामि